नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम्। गतदिने लोहिताक्षः इति नाम्नः उपरि चर्चा संपन्ना। लोहिताक्ष इस नाम के ऊपर चर्चा किए थे। अस्तु, अद्य प्रतर्दनः इत्येवं नाम अस्ति। पूर्वं श्रुतमस्ति वा प्रतर्दन इति नाम कदापि? न न तत्र श्रुतमस्ति। न अर्थमपि न जानामि। अहमपि पूर्वं बहुवारं प्रयोगः एतस्य पदस्य न श्रुतवान्, किन्तु विष्णुसहस्रनाम पठनकाले एव केवलं श्रुतम् इति चिन्तयामि। अन्यत्र प्रतर्दनः इति न श्रुतं। तर्हि अधुना अत्र किम् अस्ति? प्रतर्दन इति शब्दस्य अर्थः प्रलये भूतानि प्रतर्दयति हिनस्तीति प्रतर्दनः। हिनस्ति, प्रलयकाले भूतान् हिनस्ति। हिनस्ति इत्युक्ते नाशयति इत्येवं। तत्र हिनस्ति हिंसां करोति इति अर्थः। तर्हि हिंसां करोति वा एषः इति प्रश्नः भवेत्। प्रतर्दनः इति शब्दस्य अर्थः इत्युक्ते भूतानि प्रतर्दयति, नाशयति, मर्दयति। मर्दनं प्रतर्दनं, मर्दनं प्रतर्दनम् इत्यत्र अस्ति खलु। तत्र सर्वत्र एकविधमेव शब्दः, एकः विध एव शब्दः अस्ति। अस्तु, अधुना प्रतर्दनः इति कोशे पश्यामः। भाष्ये दृष्टं प्र इति उपसर्गः अस्ति, तर्दनः इति। तत्र एकं क्षणम्, अधुना अन्विषन् अस्मि। तत्र शब्दः न लभ्यते। प्रतर्दनः अथवा तर्दनः इति लभ्यते वा? तर्दू इति अस्ति। अधुना अन्यस्मिन् कोशे अन्विषामि। प्रतर्दन इति कश्चन शब्दः आगतः अत्र एकस्मिन् कोशे। बहु विवरणं न भवति अस्मिन् कोशे। ताडने, ताडयति, तर्दनः इत्युक्ते ताडनः। सम्यक् तर्दनं करोति, ताडयति इति। प्रकृष्टेन तर्दयति इति प्रतर्दनः। कर्तरिल्यु ताडके दिवे दास पुत्र, दिवोदास पुत्रभेदे हरिवंशे तत्र इन्द्रोपदेश्यभेदे प्रतर्दनं प्रति इन्द्रेण ब्रह्मविद्योपदिष्टेति वेदान्ते प्रसिद्धम्। ब्रह्मविद्योपदिष्टेति ब्रह्म। अस्तु, प्रतर्दनः इत्युक्ते सम्यक् रूपेण यः ताडयति सः प्रतर्दनः इत्यर्थः अस्ति। तर्हि परमात्मा ताडयति वा? सः दुष्टः अस्ति वा इति एवं भवति। तत्र किं वक्तव्यम्? एवं प्रश्नः भवति चेत्, परमात्मा तु करुणासागरः अस्ति, सः तु शान्तसागरः अस्ति, सः तु निर्विकारी अस्ति, अथवा सर्वेषां मङ्गलकरः अस्ति, सर्वविधतया सत् सद्विषयसम्पन्नः अस्ति इति। इत्युक्ते प्रतर्दनः तत्र प्रलयकाले तत्र सम्यक्
तर्दनं करोति, हिनस्ति इत्येवम्। एवं किमर्थमस्ति तर्हि तत् प्रतर्दनस्य पूर्वे अपि लोहिताक्षः एवम् अस्ति खलु, अतः लोहिताक्षः द्वयं प्रतर्दनः क्रमशः हा अस्ति खलु। एकनाम हाँ कथिते सति अग्रे तत् संबद्धमेव तत्, सा हाँ एव भावना अग्रे चलति, उसी भावना का फ्लो चल रहा है। हाँ। सः कृष्णः। कृष्णः, हाँ, हाँ कृष्ण अपि सत्तावाचक एवम् आसीत् खलु, हम्म। भवती। कृष्णः सत्तावाचकं, पुनः लोहिताक्षः, तत्र भयङ्करः प्रतर्दनः सम्यक्तया तर्दनं करोति, ताडयति इति। एवं ताडयति, यः ताडयति सः भगवान् वा इत्युक्ते आम् सत्यम्। अधुना वयं किं कुर्मः, ताडनम् इति यद् भवति तत्तु अत्यन्तं तत्र तद्विषये द्वेषः अस्ति खलु। अस्माकं कृते ताडनं नापेक्षते। यदि कश्चन ताडयति तर्हि यः ताडयति तस्य उपरि द्वेषः भवति अस्माकं। यः मारयति तस्य उपरि मह्यम् एषः ताडयति इति मनसि तस्य विषये द्वेषः भवति। सः द्वेषः द्वेषेण वयं तस्य विरुद्धं गच्छामः। अ, अथवा द्वेषेण वयं रागद्वेषैः किमपि कुर्मः। किन्तु अस्माकं कर्मफलं एवं करोति तर्हि तत् एषा व्यवस्था किमर्थं जगति अस्ति, अस्माकं दुष्टकर्मस्य किमपि दुष्टफलम् इत्युक्ते सम्यक् ताडनं, सम्यक् हिंसनं भवति अस्माकं पूर्वतनकर्मणः फलम्। एवं व्यवस्था किमर्थमस्ति? सर्वेपि दुष्टं कार्यं वा कुर्वन्तु, शिष्टं कार्यं वा कुर्वन्तु, सर्वेषामपि शिष्टं फलमेव भवतु, परमात्मा एवमेव करोतु इति चेत् तथा नास्ति। तस्य लीला एव तत्र विभिन्ना अस्ति। सः तर्दनं कृत्वा सर्वस्यापि अनुभवं कारयति सः। इत्युक्ते तर्दनं कृत्वा पाठयति। अधुना अस्माकं जीवने कष्टं भवति चेत् हे भगवान्, मह्यम् एतावत् कष्टं किमर्थं दत्तवान् इति वयं तत्र किञ्चित् भगवतः उपरि तत्र किं कुर्मः, कंप्लेंट, अध्यारोपं कुर्मः। किन्तु तदपि भगवता दत्तः प्रसादः इति स्वीकर्तव्यमस्ति। दण्डः इति यः लभ्यते जीवने, यत् कर्मफलम् इति अपि वदन्ति, तत्सर्वं भगवत्प्रसादम्। यदि मम अपराधस्य दण्डः एवं जायमानः अस्ति, मम पापस्य निवारणार्थम् एतत् बहु सहकारी अस्ति इति एकः भावः अस्ति। तेन भावनया पूर्वतनपापानि यत् किमपि दोषं कुर्वन्ति जनाः, तत्सर्वं निवारयन्ति इत्युक्ते तेन किञ्चित् मुक्ताः भवन्ति मनसा। किमपि दण्डः कश्चन उदाहरणार्थं अस्माकं कृते ताडनं कदा कदा भवति, तर्दनं कदा भवति, कश्चन अस्मान् अपशब्दैः तर्जयति चेत्, अपशब्दों से हमें सम्यक् रूपेण तर्जनं करोति चेत्, ओ मह्यं तर्दते, एषः तर्दति, तर्जनं करोति इति भावः आगच्छति। पुनः एवमेव सन्दर्भः, प्रकृतिविकोपः जातः, अस्माकं गृहे यत्किमपि भवितव्यं तत्सर्वं नष्टं जातं, तर्हि तर्दनः इति। अथवा आप्ताः बान्धवाः समये तत्र साहाय्यं कर्तव्यमासीत्, किन्तु विरोधं कुर्वन्ति इति सन्ति चेत् तदपि तर्दनम् इति मनसि भासते। अथवा एवमेव अन्यत्र अन्यत्र कुत्र कुत्र एवं भासते तर्दनं भवति इति। हा? यथा विरोधी पक्षस्य बलं वर्धते, स्वपक्षस्य बलं बहु न्यूनमस्ति, तर्हि तदा सम्यक् तर्दनं भवति। पुनः धर्ममार्गे वयं गच्छामः, सम्यक् मार्गे वयं गच्छामः, अच्छे मार्ग में हम जाते हैं,
किन्तु सम्यक् मार्गे वयं स्मः, किन्तु अस्माकं बहूनि दुःखकारणानि सन्ति। बह्व्यः समस्याः आगच्छन्ति। अ, सम्यक् मार्गे स्मः चेदपि, सम्यक् अनुसरामः चेदपि सर्वे दुष्टाः सुखेन सन्ति, अहं दुःखम् अनुभवामि इति तत्र बहुविधसमस्याः सन्ति। यथा प्रतिनित्यं भगवत् स्मरणं करोमि, किन्तु मम जीवने किमपि लाभः एव न भवति इत्येवं भासते। अथवा मह्यं कष्टं भवति, प्रतिनित्यं भगवत् स्मरणं भवति, मम गृहे सर्वमपि नष्टमस्ति। अ, मम गृहे सर्वेपि नष्टाः इत्यपि कदाचित् भवन्ति। अ, अथवा अहं प्रतिनित्यं पूजां करोमि, तर्हि मह्यं यत् प्राप्तव्यं तत् न प्राप्तं, यत् न प्राप्तव्यं तत् प्राप्यते इति। अथवा दुष्टजनसङ्गः अथवा दुष्टजनपीडा अथवा सत्कार्येषु बाधाः, किमपि उत्तमं कार्यं कर्तुं गच्छामः तर्हि तत्र बहवः बाधाः भवन्ति। एवमपि अस्ति। पुनः यत्किमपि दोषमाचरामः तर्हि सम्यक् तस्य अनुभवः अपि अस्ति। एवं विधरीत्या विविधरूपेण अस्माकं जीवने कष्टम् आगच्छति। कष्टम् इत्युक्ते तर्दनं किमपि। तर्हि सम्यक् तर्दयति इति। प्रतर्दनः कः अस्ति? एषः एव अस्ति। किमर्थं परमात्मा ताडयति इत्युक्ते तत्र एकम् उदाहरणं वदन्ति, स्मरणे आगच्छति। यथा कश्चन लोहकारः भवति, सः आदौ किं करोति? लोहं स्वीकृत्य मृत्तिकातः निष्कासयितुं सम्यक् रूपेण तस्य अ, दुष्ट पदार्थस्य मिश्रणेन सह निवर्तयितुं किमपि केमिकल्स् स्थापयति, अथवा बहुवारं तस्य जलेन निमज्जनं कारयति। अनन्तरं तत्सर्वम् अग्निना तापयति। अग्निना सन्तापयित्वा तस्य तत्सर्वं स्वीकृत्य तत्र एकं मुद्गरम् इत्युक्ते हेमर् स्वीकृत्य सम्यक्तया तस्य ताडनं सर्वं कृत्वा तस्य एकम् आकारं ददाति। तादृशम् आकारं दत्वा बहु तत्र कर्तनं एवं कृत्वा किमपि एकं सुन्दरम् आकृतिं निर्माणं करोति। तथैव ग्लास् अपि, तत्र ग्लासस् इति वदन्ति खलु, किमपि काचः इति संस्कृते। यदि ग्लास् वयम् उपरिष्टात् त्यजामः तर्हि उत्पादनेन ऊपर से छोड़ देने से किं भवति? तत्तु भग्नं भवति। ग्लास् विल् ब्रेक्, तत्र भग्नं भवति। किन्तु यदि तदेव तत्र काचं पुनः सन्तापयित्वा पुनः एवं तत्र संस्कारं दत्वा सम्यक्तया स्थापयामः चेत् तदेव ग्लास् बुलेट् प्रूफ् सदृशं भवति। बुलेट् अपि तस्य अन्तः गन्तुं न शक्यते इति परिस्थितिः भवति। तर्हि एतस्य तु सामर्थ्यं कियदस्ति इत्युक्ते ताडनम् इत्येतत् किं सर्वदा हानिकरमस्ति वा? दुष्टमस्ति वा एतत्? ताडनम् इति हिंसनम् अस्ति वा? हिंसा है क्या ये? किसी को मारना इत्युक्ते मारणं तु हिंसा एव। अन्यान् अहं हनामि, दूसरों को मैं मारता हूँ, उससे उसका तर्हि किमपि भवति इति चेत् तत्तु हिंसा एव। किन्तु कथञ्चित् जीवने तु कष्टं भवति खलु। वयं न इच्छामः, यथा कथञ्चित् अकस्मात् कुत्रापि एक्सिडेण्ट् भवति इति, अथवा अकस्मात् किमपि जातं गृहे एव, अकस्मात् इति वयं वदामः, बहु किमपि कष्टानि भवन्ति। तर्हि एकविधं हिंसनम् इत्येव स्वीकुर्मः चेदपि तर्हि तेन किम् अस्ति? तेन किम् अस्माकम् उपरि करुणां त्यक्त्वा एतस्य द्वेषेण एवं करोति वा इति चेत् द्वेषस्य परिणामः नास्ति, एतत्तु प्रीतेः परिणामः। अस्तु, एषः तु परिवर्तयितुम् अयोग्यः, परिवर्तन करने के लिए अयोग्य है,
यथा सामदानदण्डभेद इत्येवं सन्ति, तर्हि किन्तु वयं किं कुर्मः, सामस्य प्रयोगं सम्यक् न कुर्मः। साम इत्युक्ते शान्त्या आदौ सम्यक् वदामः इति, तेनैव बहु कार्यं सिद्ध्यति। किन्तु अज्ञानेन वयं साक्षात् दण्डस्य प्रयोगं कुर्मः, तत्तु बहु हानिकरं भवति। तर्हि सामदानदण्डभेद इति वचनरीत्या तत्र दण्डः इति भवितव्यं, तर्हि सम्यक् ताडयति इति, अच्छे तरीके से प्रतर्दनः, सम्यक् तर्दयति, प्रतर्दनः इति एवम् अस्ति। तर्हि एतदेव तत्र भगवद्गीतायां दंडो दमयितामस्मि, जो दमन करने वाले हैं उनके लिए मैं दंड हूँ, हम दंडः अस्मि, अयम द किं तत्र पनिष्मेंट, दंडो दमयितामस्मि। तर्हि तदेव प्रतर्दनः इति अत्र नाम आगतम्। भगवतः नाम, द नेम ऑफ गॉड इज प्रतर्दनः, सम्यक् तर्दयति। कथं तर्दयति, द्वेषेण तर्दयति वा, नास्ति, प्रीत्या तर्दयति, अथवा क्रोधेन तर्दयति वा, नास्ति, प्रीत्या तर्दयति। तर्हि तस्य नेत्रं कथमस्ति, लोहिताक्षः, भयङ्करः इत्यर्थः। तर्हि तस्य दर्शनं भयङ्करं भवति, उसके दर्शन भयङ्कर होता है, पुनः सः लोहिताक्षः, पुनः प्रतर्दनः सः इति एतावत् मनसि आगतं। किमपि वक्तव्यमस्ति वा एतद्विषये, मेहर्बादी महोदयः किमपि वदति वा? नमो नमः। नमो नमः। वर्षा भगिनी नमो नमः। नमो नमो नमः। नमः। अहं शृणोमि। अधुना तत्र वक्तव्यं नास्ति। अधुना विष्णुसहस्रनाम इति ग्रन्थः, ओ सः शृणोमि इति गतवान् वा, आगतवान्? विष्णुसहस्रनाम इति ग्रन्थः, तत्र विष्णु इति शब्दस्य अर्थः एवं भवति, यत्र विश् धातुः प्रवेशनार्थे अस्ति। विश् धातु is for pravesha, entering. Vishnu, the one who enters everywhere, तत्र यः सर्वत्र विशति सः विष्णुः इति। यथा फॉर एग्जांपल तत्र गूगल कंपनी अस्ति खलु, सः सम्पूर्णे विश्वे तस्य प्रवेशः अस्ति। he entered in whole world, इत्युक्ते सर्वत्र सर्वेषां दूरवाण्याम् अस्ति गूगल, अथवा किमपि यत् अस्ति व्यवस्था, सर्वत्र सर्वविध बिजनेस मध्ये तस्य प्रवेशः अस्ति। एव्री टाइप ऑफ बिजनेस हैव सम गूगल, तत्र किञ्चित् गूगल सर्विस इति किमपि अस्ति, अथवा गूगल प्रयोगः उपयोगः अस्ति, अथवा तस्य किमपि अधिकारः भवत्येव। तादृश बृहत् कंपनी अस्ति, बहुत बड़ा कंपनी है, उससे भी बड़ा कंपनी हो सकते हैं। तत्र मोर देन दैट देयर कैन बी सम कंपनीज तत्र भवितुम् अर्हन्ति। किन्तु तत्र विष्णु इति शब्दः किं वदति, विष्णु दिस् सेस्, तत्र सर्वत्र यः विशति सः विष्णुः, द वन हू एंटर्स एवरीवेयर, तत्र सर्वत्र यः विशति सः विष्णुः इति अस्ति। तस्य सर्वत्र विशति इत्युक्ते यस्य प्रभावः सर्वत्र अस्ति, यस्य प्रभावः, प्रभावः इत्युक्ते किं वक्तव्यम् आङ्ग्लभाषायाम्, एनर्जी। तर्हि सर्वत्र यत् जगत् यत्किमपि अस्ति, सर्वत्र कस्यचन प्रभावः अस्ति, someone has his प्रभाव in everywhere, तादृशः विष्णुः इति तत्र अस्ति। तस्य सहस्रनामानि सन्ति, 1000 नेम्स वर्ते। भारतीय संस्कृतौ अस्माकं संस्कृतिः या अस्ति तत्र एवम् आगतं। तर्हि
विष्णुः इति कः अस्ति तस्य व्याख्यानं सहस्रनामानि सन्ति। विष्णु इति शब्दस्य व्याख्यानं सहस्रनाम अस्ति। 1000 नेम्स् डिस्क्रैब्स् one नेम्, one थिङ्ग्। तर्हि किमेकं दैवतं, तत्र मङ्गलानां च मङ्गलं, मंगल से भी मंगल क्या है, द वन थिंग विच इज प्यूरर देन प्यूर प्यूर इति, अथवा दैवतं देवतानां च, गॉड्स गॉड, विच वन थिंग इज गॉड्स गॉड, अथवा by knowing one thing, तत्र एकस्य ज्ञानेन अस्माकं तृप्तिः कथं भवति, how we can get संतृप्ति, whom to we know, धर्मस्य धर्मः कः, तत्र किमस्ति, को धर्मः सर्वधर्माणां, what is dharma of all dharmas, इति, all dharma means तत्र सर्वेषाम् आधारस्यापि परमाधारः कः इत्यादि प्रश्नस्य उत्तररूपेण एतत् सर्वम् आगतम् अस्ति। दीस् एव्री नेम्, तत्र बैकग्राउंड इज लाइक दिस, बैकग्राउंड एवम् अस्ति। अधुना कृष्णः इति तत्र प्रगतदिने चर्चितं, लोहिताक्षः इति गतदिने चर्चितं, प्रतर्दनः इति अद्य चर्चितं, अधुना चर्चितं। सम्यक् तर्दयति, द वन हू तत्र तर्दनं करोति, दण्डं ददाति, द वन हू पनिशस् इति। मह्यम् तर्हि अथवा आमां वदतु। किमपि वदति वा भवती? मह्यम् वदतु, मेहरबानी महोदय वदतु। न अहं शृणोमि, अनन्तरं वदामि। अस्तु, वदतु वर्षा भगिनी। मह्यम् एकस्मरणे किम् आगतं कि श्रीमद्भागवते एवम् अस्ति, कुन्ती माता सदैव किं परमात्मा समीपे किं अपेक्षे किं प्रार्थयति कि मह्यं दुःखं ददातु एवं। का प्रार्थयति? कि दुःखं ददातु। का प्रार्थयति? द्रौपदी वा? न, कुन्ती माता। कुन्ती, हाँ हाँ। सा एवं प्रार्थनां करोति कि मह्यं दुःखं ददातु, मह्यं मम परिवार कृते। किमर्थं यदि दुःखं भवति तदा केवलं तदा अहं कृष्णस्य किं स्मरणं करोमि। अतः यदि सर्वदा दुःखं भविष्यति तर्हि अहं सर्वदा तस्य स्मरणं करिष्यामि। अतः मह्यं दुःखं ददातु एवं मह्यम् इदानीं स्मरणे आगता। अतः आमां सत्यम्। इत्युक्ते एतत्तु परमात्मा दण्डयति इत्येतत् अभिमानेन केचन वदन्ति, ओ यु आर् द सिन्नर्स्, भवन्तः पापिनः, भवतां परमात्मा दण्डं ददाति। अस्तु, तद् ददाति, किमर्थं तत् किमपि अभिमानेन एवं वक्तव्यस्य अपेक्षा नास्ति। यदि किमपि अस्ति, कश्चन पापम् आचरति, तर्हि प्रीत्या तस्य उद्धरणार्थं किमपि कर्म कर्तव्यम्, अस्माभिः सहायता करणीया, तेषां मनः परिवर्तनं कर्तुं प्रयासः करणीयः। तेषां मनः न परिवर्तितम् अस्ति तर्हि दण्डेन प्रयासं कुर्मः, अस्माकं कर्तव्यमस्ति चेदेव। यदि अहं तत्र आरक्षकस्थाने अस्मि, कश्चन पापं करोति, तर्हि मम कर्तव्यं भवति तस्य दण्डनं, तस्मै दण्डं ददामि इति मम कर्तव्यं भवति। नो चेत् व्यवस्था नास्ति। किन्तु अहम् अन्यः अस्मि, किन्तु अन्यः भूत्वा अहं दण्डनं ददामि इति चेत् तत् सम्यक् नास्ति। इत्युक्ते मरणदण्डनम् अहमेव ददामि, न्यायालयस्य कस्यापि अपेक्षा मास्तु, ऐ डोण्ट् वाण्ट् कोर्ट्, ऐ डोण्ट् वाण्ट् एनिथिङ्ग्, अहमेव स्वयं पर्याप्तः अस्मि एतस्य मारणार्थम् इति न कर्तव्यम्।
एतत् किमर्थम् उच्यमानमस्ति? आदौ किम् आरब्धवान्? एवम् अहम् उक्तवती खलु तत् सा माता कुन्ती सर्वदा दुःखं तदेव अन्यस्य निन्दार्थम् एतस्य प्रयोगः अस्ति। ये परमात्मा भवतं दण्डयति, भवान् पापी अस्ति, भवतां सर्वेषामपि नाशः भवति, भवतां कृते किमपि न लभ्यते, नरकं नरकं प्राप्यते, परमात्मा नरकं ददाति तुभ्यम्, अथवा अहं शपम् इत्युक्ते एवम् अभिमानेनापि कदाचित् कथनं श्रूयते समाजेषु। अभिमान से भी कहना सुनाई देता है, किंतु प्रतर्दनः इति शब्दस्य एवम् अर्थं स्वीकर्तव्यं वा? तुम पाप कर रहे हो, तुम दुष्ट कार्य कर रहे हो, परमात्मा तो प्रतर्दन है, प्रतर्दनः अस्ति, एषः तर्दनं करोति, तर्हि तिष्ठतु, भवतः कृते पापं भवति, भवतः नरकं भवति, एवं वदामः वा इति चेत् तथा न अत्र स्वीकर्तव्यम्। अधुना अस्माकमेव जीवने बहवः कष्टाः भवन्ति। तस्मिन् सन्दर्भे वयं अस्माकं मनः विचलितं न भवेत्। यत् दण्डं दत्वापि मह्यं करुणां दर्शयति इत्येवं दण्डमाध्यमेन मह्यं परमात्मा उद्धरति माम् इति। यथा एवमपि वदन्ति, यदा कश्चन प्लेयर्, खिलाडी कन्दुकं तत्र कन्दुकं स्वीकृत्य अधः किमर्थं ताडयति, नीचे क्यों मारता है? उपरि आगच्छतु इत्येव खलु, ऊपर आने के लिए ही नीचे मारता है। क्रीडापटुः तत्र वालीबाल् भवतु अथवा किमपि भवतु, तत्र अधः किमर्थं सः अधः नास्ति, एषः तत्र फुट्बाल् नास्ति, बास्केट्बाल् इत्यादिषु अधः पृथिव्यां किमर्थं ताडयन्ति, पृथिवीं किमर्थं प्रेषयन्ति ताडनं कृत्वा कन्दुकम्? उपरि आगच्छतु इति। तथैव बहु तत्र बहुषु सन्दर्भेषु अस्माकं मनसि भवति, किमर्थं मम अधःपतनं जायमानमस्ति, परमात्मा किमर्थं मह्यम् अनुकूलतां न ददाति, किमर्थं मह्यं पीडां ददाति, किमर्थं पीडा आगच्छति जीवने, किमर्थं समस्याः सन्ति, किमर्थं मम कृते प्रियजनाः नष्टाः अभवन्, प्रियजन क्यों नष्ट हो गए, अथवा किमर्थं मम विरोधं सर्वेपि कुर्वन्ति, अहं किमपि कस्यापि अहितं न इच्छामि, किमर्थं सर्वेपि मम विरोधं कुर्वन्ति, सर्वेपि मह्यम् एवं किमर्थं कारयन्ति, मह्यम् एवं कष्टतमपरिस्थितिः किमर्थमस्ति इत्येवं चिन्तयामः चेत् तदेव खिलाड़ी जब बॉल को नीचे गिराता है तब ऊपर ले आता है, उपरि आनयति इति। इत्युक्ते तादृशमेव अस्ति। अधुना अस्माकमपि जीवने यत्किमपि एवं भवति तर्हि किमपि अस्माकं दार्ढ्यार्थं भवति। तदेव लोहस्य उदाहरणं स्वीकृतं, सम्यक्तया सन्तापं कृत्वा तस्य एकं स्वरूपं दीयते। बुलेट् प्रूफ् ग्लास् अपि तथैव सम्यक् संस्कारेण भवति। एवमेव शिला अपि, शिल्पः अपि सम्यक् रूपेण संस्कारेण उत्तमः शिल्पः, सुन्दरः आकृतिः भवति। सुन्दर आकृतिः भवति। एवमेव अस्माकं जीवनेऽपि कष्टं, ताडनम् इति यदि प्राप्यते, तर्दनं, तर्हि अस्माकं मनः किञ्चित् दृढः भवति, मजबूत् बनता है। यथा बाल्ये अस्माकं स्थितिः कथम् आसीत्, केचन एकं लघुवाक्यं वदति चेदपि रोदनम् आगच्छति स्म, रोना आता था। अधुना एवं भवति वा? बाल्ये यथा भवति तथा अधुना भवति वा? नास्ति खलु। किमर्थं नास्ति? तत्र अस्माकं किञ्चित् सामर्थ्यम् आगतं तेन। एतत् सर्वं सोढुं सामर्थ्यम् आगतं। तर्हि तदेव सामर्थ्यं तत्र कष्टेन भयं निवारयति खलु। अधुना यः कोऽपि बाल्यादारभ्य कोऽपि किमपि न तर्जितवान्, किंतु अधुना किमपि दायित्वं दत्तं समाजे, समाज में कोई एक दायित्व दे दिया गया है।
बाल्यादारभ्य एकमपि तर्जनं सः न प्राप्तवान्। एकोऽपि तं न तर्जितवान्, एकोऽपि तस्य पुरतः किमपि न उक्तवान्। तादृशम् अन्यत् स्थानं सम्प्रेष्य दूसरे जगह को भेजकर तत्र सामाजिक व्यवस्थायाः किं दायित्वं प्रयच्छन्ति चेत् यदि सः शान्त्यापि सर्वं करोति पूर्वं, यदि कश्चन दुष्टः तत्र अस्ति, दुष्टभावना यस्य कस्यापि अस्ति, दुष्टकार्यं यः कोऽपि करोति, तस्य सः किमपि एतं तर्जयति चेत एतस्य तु बहु क्लेशः भवितुमर्हति। इसका बहुत ही क्लेश हो सकता है। यथा सः तु बाल्यादारभ्य न दृष्टवान्, तर्हि यत्किमपि ताडनं, तर्दनं भवति तत्सर्वम् एक मजबूती के लिए, एकं दार्ढ्यार्थम् इति चिन्तनीयम्। अतः प्रतर्दनः इति नाम्ना हे परमात्मा हिंसकः इति भा नास्ति, सः हिंसकः नास्ति। सः किं हिंसयति? अस्मान् हिंसयति वा? नास्ति। जीवकोशादीनि भवन्ति, नश्यन्ति। तत्रैव जीवकोशादीनाम् एवं तत्र विकारः भवति केवलम्। अथवा जीवकोशस्यापि हिंसनं करोति सः इति चेत्, तर्हि वयमपि हिंसनं कुर्मः खलु, प्रतिक्षणं जीवकोशस्य नाशं कुर्मः खलु इति भवति। अथवा जीवकोशेषु आत्मा नास्ति, मनुष्ये आत्मा भवति, तर्हि जीवकोशस्य तु हिंसनमेव नास्ति चेत् अस्तु, मनुष्यस्य आत्मा भवति, किन्तु मनुष्यं किं करोति? केवलं जीवकोशस्य हिंसनं भवति खलु इत्येवम्। इत्युक्ते अहं किं वदामि इत्युक्ते हिंसा इत्युक्ते एतत् हिंसा नास्ति इति। अधुना प्रतर्दनः तर्दनं करोति, एतत् हिंसा कथं भवति इति प्रश्नः। केचन वदन्ति एतत्तु हिंसा अस्ति। नृसिंहः नरसिंहावतारः हिंसकः अस्ति, हिंसां करोति। रामः हिंसां करोति दुष्टान् मारयितुं। कृष्णः हिंसां करोति। तर्हि हिंसा अस्ति वा तत्तु? अथवा पिता पुत्राय किमपि उत्तमं पठतु इति एवं भावनया ताडयति चेत् हिंसा। माता एवं करोति चेत् हिंसा। इत्येवं कुर्मः चेत् मातुः उपरि, पितुः उपरि कदा श्रद्धा कथं भवति? माता माता हिंसां करोति, पिता हिंसां करोति इति भावः वर्धते चेत् तेषाम् उपरि श्रद्धां विहाय तेषाम् उपरि ते सम्यक् न सन्ति, अज्ञानिनः इति भावनया अहङ्कारः आगच्छति। तर्हि तदेव हिंसनम् इति तत्र वस्तुतः नास्ति, तस्य पृष्ठे विद्यमानम् उद्देश्यं किमस्ति इति एकं। पुनः उद्देश्येण सह तत्र किमपि रागद्वेषः अस्ति वा इत्यपि चिन्तनीयं। केऽपि रागद्वेषाः सन्ति, तर्हि अस्तु, दुष्टम् अस्ति, एतत्तु हिंसा अस्ति इति वक्तुं शक्यते। किन्तु रागद्वेषः नास्ति, केवलम् एक मजबूती के लिए ऐसे कोई तर्दनं भवति, तर्हि उत्तममेव अस्ति खलु। अहमपि बहु आनन्दम् अनुभवामि। मम बाल्ये किञ्चित् तर्दनं कृत्वा, तर्जयित्वा, ताडयित्वा बहु किमपि पाठितवन्तः मह्यं। दे टाट् सो मेनी थिङ्ग्स्। तत्र तत्सर्वं स्मृत्वा बहु आनन्दः भवति। तेषां करुणावशात्, कृपावशात् अहम् अधुना किमपि सच्चिन्तनं कर्तुम् अहं शक्नोमि इति। बहुत्र एवं कृतवन्तः। पुनः विद्यालयेषु अन्यत्र अन्यत्र बहवः कष्टाः जीवने समागताः। तर्हि तदर्थं अधुना यत्किमपि अहं वदन् अस्मि, तत्र जीवनानुभवः इति एकः भवति। इत्युक्ते तत्र यत्किमपि कष्टम् इत्यादि अनुभूतम्, अथवा जीवने यत्किमपि कष्टम् आगतं, तत् सहायकम् अस्ति अधुना आनन्देन वक्तुम्, आनन्देन भवितुं। तर्हि एतत् सर्वं रोचकम् अस्ति जीवने। एवं कथा, बहु रोचककथाः तत्र सङ्घटिताः जीवनस्य बाल्यादारभ्य एतावत्पर्यन्तं। कष्टनष्टादयः बहवः सन्ति, सुखांशाः सन्ति, दुःखांशाः सन्ति, सर्वमपि अस्ति।
पुनः मनसः परिपक्वता अपि बहुवारं बहुत्र एवं तर्दनं सम्प्राप्यैव पक्वता समायाति। तर्हि प्रतर्दनः इति यः अस्ति तादृशकरुणावान् अस्ति। प्रतर्दनं यह करोति, जहाँ से ये प्रतर्दन हो रहा है, बाय whom, केन एतत् प्रतर्दनं येन एतत् प्रतर्दनं भवति, सः विष्णुः। ही इज विष्णु। ही एंटर्स एवरीवेयर, सर्वत्र तस्य प्रभावः अस्ति। प्रभावः इत्युक्ते तस्य भवनम, उसका अस्तित्व है। प्रभावः अच्छा अस्तित्व, प्रभावः। अस्तु। क्षम्यताम्। अ, विष्णुनाम विषये बहवन् अवदत् यत् उक्तवान् आसीत् यत् विष्णु प्रविशति सर्वत्र अ, सर्वत्र प्रविशति, किन्तु नु प्रत्ययः किम् अस्ति? कानिचन नु इति। कानिचन शब्दानि नु सन्ति। तर्हि अहम् उदाहरणार्थं देहनुः अ, देहनुः देहनु अ, देहनु is क्षीरं ददाति आं ददाति। जानामि जानामि, धेनुः। विष्णुः नुः नु प्रत्ययः किं करोति? किमर्थम् अस्ति इति अहम् एकवारं पुनः वदामि। तत्र विष्णुशब्दस्य बहुविध अर्थतया, तत्र विविधार्थैः प्रयोगः अस्ति। अधुना विष्णु इति शब्दस्य विषये अहं वदामि। एकं क्षणम् अत्र दृष्ट्वा। कारके तर्हि पुरुषं मे वेदं विश्वम् इत्यादिषु किञ्चित्, अथवा विशति विश्वं ब्रह्म इति श्रुतेः। विष्णुशब्दस्य भाष्यम् एकवारम् उद्घाट्य अहं वदामि। एकवारम् उद्घाटयन् अस्मि। किञ्चित् तिष्ठतु, वदामि। अस्तु। यथा यथा एते उक्तवन्तः तदेव वदामि चेत् मह्यं तत्र आनन्दः भवति। तथैव मम मनसि यत् स्मरणे अस्ति तावद् वदामि चेत् मह्यं पूर्णम् इति न भासते। एकवारम् अत्र बहु भाष्यं तु बहु दीर्घमस्ति, अतः कुतः इत्यादि। वर्षा भगिनी, दिव्या भगिनी भवत्याः कानिचन शब्दानि स्मरणम् आयाति यत् नु इति प्रत्ययः सन्ति। अधुना अधुना देहनुः अत्र लब्धम्। शृणोमि। अधुना किं लब्धम्? वेविष्टि व्याप्नोति इति विष्णुः। वेविष्टि व्याप्नोति इति विष्णुः। विषव्याप्त्यभि वेविष्टि इत्युक्ते प्रवेशं करोति इति। वेविष्टि प्रवेशयति। व्याप्नोति, व्याप्त, एव्रिवेयर, व्याप्तिं करोति इति विष्णुः। व्याप्नोति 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 नु is from व्याप्नोति। तथा वक्तुं न शक्यते। तत्र व्याकरणं तु अहं सम्यक्तया नाधीतवान्। तस्य अध्ययनेन किञ्चित् ज्ञातुं शक्यते। व्यभिधायिनो नुक् प्रत्ययान्तस्य रूपं विष्णुरिति। नुक् प्रत्ययम् इति किमपि अस्ति। नुक् इति किमपि प्रत्ययः। देयर इज अ प्रत्यय इन व्याकरण कॉल्ड नुक्। विष्णु विषव्याप्त्यभिधि
व्यभिधायिनो विषव्याप्त्यभिधायिनो व्याप्ति विष विष धातोः नुक् प्रत्ययान्तस्य रूपमिदं विष्णुः। नुक् प्रत्यय के अंत में ये विष्णु शब्द आता है। देश काल वस्तु परिच्छेद शून्य इत्यर्थः। देश काल वस्तु परिच्छेद शून्य तत्र सर्वत्र सः अस्ति इति। सर्वत्र व्याप्तिः तस्य अस्ति। देश केवलम् एतद् देशे अस्ति। ही इज ओनली इन दिस प्रदेश। वी कैनॉट से लाइक दैट। अथवा ही इज ओनली इन दिस टाइम। कालेन परिच्छेदः तस्य नास्ति। देश परिच्छेदः नास्ति। काल परिच्छेदः नास्ति। ही इज ओनली लिव्स फॉर दिस टाइम। तत्र एतावदेव कालः इति नास्ति। काल परिच्छेदः नास्ति। वस्तु परिच्छेदः नास्ति। ही इज ओनली दिस। एषः केवलम् एतदेव। वी कैनॉट से लाइक दिस। ही इज ओनली दिस। ही इज ओनली he can be only this time. He can be only in this place. He is only this इति नास्ति। देश परिच्छेदः नास्ति। काल परिच्छेदः नास्ति। वस्तु परिच्छेदः नास्ति। देश काल वस्तु परिच्छेदं विना सर्वत्र यः व्याप्नोति, सर्वत्र सः यः विशति, सः विष्णुः इत्यर्थः। व्याप्तो मे रोदसी पार्थ क्रांतिश्चाभ्यधिका स्थिता क्रमणाच्चाप्यहं पार्थ विष्णुरित्यभिसंज्ञितः। व्याप्तो मे रोदसी पार्थ इत्युक्ते सर्वत्र सः व्याप्तः इति। अहं सम्यक् न बोधयामि, किन्तु विष्णु सर्वत्र प्रविशति, सः ओदिष्यति। सः ओदिष्यति, केवलं सः ओदिष्यति, सर्व प्रविशति। The one who enters everywhere, he is Vishnu. विष्णु शब्दस्य अर्थः एवम् अस्ति। एव्रिवेर् एण्टरिङ्ग् इत्युक्ते केन रूपेण सः प्रविशति इत्युक्ते, यथा उदाहरणं दत्तं, यथा किमपि एकं ग्लोबल् कम्पनी अस्ति किमपि, तत्तु सर्वत्र सम्पूर्ण जगति सर्वेषु तस्य प्रभावः अस्ति। सर्वेषु राष्ट्रेषु तस्य प्रभावः भवति। अथवा सर्वेषाम् अन्तः तस्य प्रभावः भवति, अथवा तस्य नियन्त्रणं सर्वेषु विषयेषु भवति इति। किन्तु एतत् ग्लोबल् कम्पनीस् इति वदामः, तेषामपि न्यूनताः सन्ति। ते सर्वत्र न विशन्ति। दे डिड् नाट् एण्टर् एव्रिवेर्। इत्युक्ते तेषां गूगल् कम्पनी एव सर्वं करोति वा इति चेत्, तत्र गूगल् कम्पनी किमपि सूर्यस्य प्रकाशं ददाति वा? प्रकाशदाने तस्य किमपि योगदानमस्ति वा? गूगल् कंट्रोल्स सनराइज सनसेट्स इति नास्ति। एवं नास्ति। गूगल् किमपि फलम् उद्भावयति इति नास्ति। किमपि जगति यानि कानि च फलानि उद्भवन्ति तानि उद्भावयति इति नास्ति। अथवा गूगल् कम्पनी किमपि मनुष्यस्य नेत्रं, पादौ, कर्णे, एतत् सर्वं सः तत् करोति वा इति चेत् नास्ति। किन्तु तस्य व्याप्तिः बहु अस्ति। बहुविध बिस्नेस् मध्ये अथवा बहुविध क्षेत्रेषु, केवलं बिस्नेस् नास्ति, मनोरञ्जनादिक्षेत्रेषु तस्य व्याप्तिः बहु बृहदस्ति। यूट्यूब् इति अथवा गूगल् मीट् इति इत्येवं बहुविध क्षेत्रेषु तस्य व्याप्तिः अस्ति। पुनः ते सर्वेपि विषयाः सर्वत्र सन्ति। सम्पूर्ण जगति पश्यामः चेत् गूगल् इत्यस्य प्रयोगं सर्वेपि कुर्वन्तः सन्ति। किमर्थं? सर्वेषां कृते आधारः अस्ति। तत्तु सर्वेषां कार्याणां कृते आधारः, सहायकः अस्ति। यथा गूगल् कम्पनी सर्वत्र प्रवेशः अस्ति, तथैव यस्य प्रवेशः सर्वत्र अस्ति। सूर्योदये तस्य प्रवेशः, सूर्योदय भी उसके प्रवेश से ही होता है। तत्रापि प्रविष्टमस्ति। सूर्ये अपि सः प्रविष्टः। तत्र सूर्यस्य तापनशक्तिः अपि तेनैव आगच्छति।
अथवा फलं तेनैव उद्भवति। जगति यत् यत् कर्म भवति तत्सर्वं तेनैव भवति इति। जगति यत् किमपि अवशिष्टं तत्सर्वं केन भवति? यत् कारणमस्ति, द रीजन् फार् एव्री वर्क् इन् द होल् वर्ल्ड्, एव्री वर्ब्, तत्र किमपि कार्यं भवतु तस्य सर्वस्य कारणं यदस्ति, सम् रीजन् इस् देर्, देर् मस्ट् बि सम् रीजन् फार् आल् एक्टिविटीस् इन् होल् वर्ल्ड्। तत्र अवश्यं कश्चन कारणं भवेदेव। तस्य कारणस्य नाम विष्णुः इति तत्र अत्र सार्थकम् अर्थसहितं नाम एवं भवति। यथार्थं नाम विष्णुः इति। तर्हि विष्णुसहस्रनाम्नि एकं नाम एतत् प्रतर्दनः इति। सर्वत्र सः प्रविष्टः अस्ति। तर्हि दण्डनीतिः अपि तस्यैव अस्ति खलु। आल्सो गिविङ्ग् दण्ड तत्र दण्डस्य प्रदानं सः एव करोति। तर्हि जीवने कष्टं, तर्हि प्रतर्दनः, वो भगवान् मह्यं तर्दनं दत्त्वा, तत् सम्यक्तया तर्दनं कृत्वा मह्यं बलं ददाति इत्येवं तस्य विषये प्रीतिः वर्धनं भवेत्। अतः जीवने कष्टं दृष्ट्वा, अय्यो अहं तु भगवन्तम् अन्वेष्टुम् आगतः, अत्र तत्र भ्रमणं कुर्वन् आसं भगवतः अन्वेषणं कर्तुं, किन्तु कष्टमेव कष्टं। भगवान् कः इति अन्विष्य किमपि आचरणानि करोमि, कुछ आचरण कर रहा हूँ। जगति ते अन्ये किमपि सुखेन सन्ति, अहं तु सुखेन एव नास्मि इत्येवं संशयः तत्र के भवितुमर्हति मध्ये। यथा कष्टम् आगच्छति चेत् तत्र अस्माकं वयं किमर्थं परमात्मदर्शनं प्राप्तुम् इच्छामः? वै वि वाण्ट् टु नो गाड्, वै वि वाण्ट् टु नो परमात्मा इत्युक्ते सर्वेपि आनन्दम् इच्छन्ति। आनन्दमेव ब्रह्म। आनन्दं, द हैप्पिनेस् अथवा सन्तोषः, तत्र काम्नेस् इति यदस्ति तदेव सर्वेपि इच्छन्ति। एव्रीवन् वाण्ट्स् देट्। किमर्थं? तस्यैव स्वरूपाः वयं स्मः। तस्यैव स्वरूपः इत्युक्ते अस्माकम् अन्तः अपि आनन्दः अस्ति, आनन्दस्वरूपः अस्ति, किञ्चित् शान्तता अस्ति। सर्वेपि अज्ञानं न इच्छन्ति। नो वन् वाण्ट्स् टु बी इग्नोरेण्ट् अथवा अज्ञानिनः भवितुं नार्हन्ति। सर्वेपि ज्ञातुम् इच्छन्ति सर्वमपि, यथाशक्ति ज्ञातुं प्रयासं कुर्वन्ति। तर्हि एतस्मिन् मार्गे वयं निष्फलाः भवामः मध्ये मध्ये। निष्फलाः भवामः इत्युक्ते किमपि फलं न प्राप्यते, सफलाः न भवामः। तर्हि किमपि एवमेव कश्चन मार्गं दर्शयति, किमपि एकम् एवं गच्छतु इति बहवः बहु किमपि वदन्ति। बहुत सारे लोग बोलते हैं तत्सर्वं कुर्वन् अस्मि, अत्रापि सुखं नास्ति, तत्रापि सुखं नास्ति इत्येवं संशयः भवितुम् अर्हन्ति। किन्तु तादृशसन्दर्भे स्मरणं किं कर्तव्यं? प्रतर्दनः इति यः अस्ति सोऽपि परमात्मैव, एषः बहु मजबूती देता है इन सब से। तर्हि प्रतर्दनः इति नाम बहु सार्थकम् अस्ति। तत्तु किमपि हिंसकः इति तस्य तात्पर्यं नास्ति। तर्दनं करोति इति चेत् सः हिंसकः नास्ति, करुणामयी अस्ति इत्येव। करुणया सः तर्दनं करोति अथवा क्रीडनम् अस्ति। एतत् सर्वं लीला अस्ति तस्य, तन्मध्ये एवं भवति। किन्तु वयमपि जीवने बाल्यादारभ्य यद्यत् कष्टं प्राप्तवन्तः तस्य सर्वस्य निन्दां कुर्मः वा? यः मां ताडितवान् तेषां निन्दां कुर्मः वा? इत्युक्ते बाल्ये मह्यं ताडितवन्तः, तर्जितवन्तः, एतत् सर्वं मम हिताय आसीत्, अधुना अहम् अवगच्छामि एतस्य लाभः कः इति वयं वदामः। तर्हि तथैव अधुना किमपि कष्टम् आगतं चेत् अग्रे एतस्य फलं किमपि उत्तमम् अस्ति, अस्माकं पापनाशः अथवा किमपि भवति,
विविधैः रूपैः अन्येषाम् अपशब्दैः निन्दनं वा भवतु अथवा ताडनं वा भवतु अथवा एतत् सर्वम् अभिमानस्य नाशार्थं भवति, अभिमान के नाश के लिए। पुनः मनोबलस्य वर्धनाय, अभिमानस्य नाशने के किंचित तर्दनं भवति परमात्मनः। अभिमान को नष्ट करने के लिए थोड़ा बहुत तर्दन होता है। पुनः एतस्य किं मनः मजबूत मनसः तत्र दार्ढ्यार्थं तर्दनं भवति। एवमेव बहुविध तर्दनानि भवन्ति। अथवा अहं सर्वं करोमि इति यत्र अभिमानः अहङ्कारः इति यत् सर्वं भवति तस्यापि निवारणं भवति। अस्तु, भवान् सर्वं कर्तुं शक्नोति, तत्र तु क्लेशः नास्ति। सामर्थ्यं तु मनुष्यस्य अन्तः विद्यमानस्य सामर्थ्यम् अस्ति सर्वं। यथा उदाहरणार्थं मोबैल् स्क्रीन् मध्ये सर्वविध जगति भूतकाले विद्यमान फोटोस्, भविष्यत्काले भवितव्यस्य, वर्तमानकाले भवस्य सर्वस्य चित्रं दर्शयितुं सामर्थ्यम् अस्ति वा न वा? यथा शतवर्षानन्तरम् एतदेव दूरवाणीं स्वीकृत्य शतवर्षानन्तरम् एकं फोटो स्वीकरोमि चेत् दूरवाण्यां सामर्थ्यमस्ति तदपि कैप्चर कर्तुम्, अधुनापि अस्ति सामर्थ्यम्। अभी भी दूरवाणी के अंदर जगति यद्यदस्ति तत्सर्वं ग्रहणं कर्तुं सामर्थ्यम् अत्र दूरवाण्याम् अस्ति। एक छोटा सा डिवाइस है, ब्रह्मांडे यत्किमपि अस्ति। अधुना अहं एवमेव आरंभं करोमि चेत्, फोटो क्लिक करना आरंभ कर लिया तो ऐसा एवमेव एकं फोटो अत्र स्वीकृतवान्, द्वितीयं फोटो किञ्चित् दूरं गत्वा 1 किलोमीटर दूरं गत्वा स्वीकरोमि, तृतीयम् इतोपि किलोमीटर गत्वा, एवमेव जगति विद्यमान पदार्थेषु एतत् फोटो स्वीकर्तुं दूरवाण्याः सामर्थ्यं नास्ति इति वदन्तु। इस फोटो को लेने का सामर्थ्य नहीं है, ऐसा कुछ है क्या इत्युक्ते, अस्तु सामान्यतया तस्य सर्वत्र ब्रह्माण्डस्य मूले भवतु अथवा अस्माकं गैलेक्सी त्यक्त्वा बहिर्गच्छामः, तत्रापि किमपि फोटो स्वीकर्तुं दूरवाण्याः सामर्थ्यं तु अस्ति। फोटो लेने के लिए कोई होगा या नहीं वो पता नहीं, किंतु सामर्थ्यं तु अस्ति अस्य। तथैव जीवः इति यः अस्ति तस्य सामर्थ्यम् अस्ति, सर्वं सः द्रष्टुं शक्नोति, सर्वं कर्तुं शक्नोति इति। तथापि तत् वयं न पश्यामः, अन्तः विद्यमानं तत्त्वं न पश्यामः, किन्तु बाह्यरीत्या, बाहर से हम चाहते हैं कि मम फोन अस्ति, इस फोन से मैं सभी फोटोस ले लेता हूँ इति गच्छामः चेत् भवति वा? नैव शक्यते, कदापि न शक्यते। अधुना सामर्थ्यम् अन्तः विद्यमान तत्त्वस्य अस्ति, वयं तत्त्वं न पश्यामः, केवलम् उपरिष्टात् स्थूलं विषयं दृष्ट्वा अहं सर्वं कैप्चर करोमि इति चिन्तयामः चेत् हमें एक ही जगह, अहं यदा फिल्मिंग करोमि, फिल्म मेकिंग इति कार्यमस्ति, मह्यं बहु मनसि आगच्छति इस फोन का सामर्थ्य कितना है, यह एतावदस्ति, किन्तु एतावत् सामर्थ्यं बहिः अस्ति, अन्तः अस्ति चेदपि बहिः केवलम् एकम एकम वीडियो अस्माकं कृते यथा अपेक्षितं, जैसा चाहिए वैसे एक वीडियो लेने के कितना कष्ट होता है, कियत् कष्टं भवति इत्येवं। तथैव एतस्य स्थूलदेहस्य अभिमानेन वयं सर्वं साधयितुं प्रयासं कुर्मः, स्थूल शरीर के अभिमान से। अन्तः तु यदस्ति तस्य तु अपरिमितं सामर्थ्यमस्ति, अनलिमिटेड अनन्तवीर्यमस्ति अन्तः विद्यमानस्य तत्त्वस्य, प्रकाशस्य। किन्तु बहिः स्थूलाभिमानेन, केवलं स्थूलाभिमानेन पुनः अन्तः विद्यमानस्य तत्त्वस्य च तत्र किञ्चित् मिश्रणं किमपि कृत्वा अहं शरीरे विद्यमानः अहम् अहम् इति मत्वा, तर्हि किं कुर्मः, अभिमानेन सर्वं साधयामि इति चिन्तयामः। तदा अस्तु साधयति वा, दूरवाणीं सर्वत्र स्वीकृत्य गच्छति वा, तर्हि भवतः फोन हीट भवति, आपका फोन हीट होगा ही। बहुत फोटो ले लिया तो स्टोरेज फुल होगा। सामर्थ्यं तु अस्ति दूरवाण्याः, स्टोरेज निष्कासयामः चेत् पुनः स्वीकर्तुं शक्यते,
चित्राणि तर्हि जरामरणम् इति भवति खलु, तदपि भवति। तथापि अहं किमपि डिवैसस् चेञ्ज् करोमि, मरणं भवति तर्हि अहं तावत्पर्यन्तं किमपि हार्ड्वेर्स् परिवर्तनं करोमि, क्रमशः हार्ड्वेयर को धीरे धीरे एक एक चेंज करके लेता जाता हूँ। तर्हि सर्वमपि परिवर्तितं, कैमरा अपि अन्यत् परिवर्तितं, दूरवाण्याः सर्वमपि हार्ड्वेयर परिवर्तितं, तथापि तत्र चित्रं स्वीकृत्य गच्छामि। तर्हि तथापि कष्टम् आगच्छति खलु। एवम् अभिमानः भवति चेत् कष्टमेव भवति। तर्हि तत्तु करुणया तत्र ददाति, अन्तः एव सामर्थ्यम् अस्ति चेत् किमर्थं बहिः सर्वत्र अस्माभिः स्थूलविषयं तत्र गन्तव्यम् इत्येवम् अस्ति। तर्हि प्रतर्दनम् इति यत् अस्ति तत्तु हिंसनं नास्ति, वो हिंसा नहीं है, तत्तु उत्तमम् अस्ति इति, अस्माकं कृते करुणा अस्ति इत्येवं चिन्तयामः। एतस्य प्रयोगम् अन्येभ्यः निन्दां कर्तुं न कर्तव्यं। परमात्मा प्रतर्दनः अस्ति, त्वां दण्डयति, तिष्ठतु, तुम्हें दंड देता है। यदि बालेभ्यः वदामः, कोई हमारे लिए अधिकार है तो बोल सकते हैं, कश्चन गुरुः अस्ति चेत् शिष्याय वदति, एवं चेत् भवतः दण्डः भवति, परमात्मा प्रतर्दनः अस्ति इति। किन्तु हे तु यु आर् सिन्नर्, त्वं पापी अस्ति, त्वं दुष्टः अस्ति, भवतः भवति, अहं ज्ञानी अस्मि, मैं ज्ञान के मार्गे में हूँ, अहं ज्ञानमार्गे अस्मि, भवान् पापी अस्ति, भवतः कृते दण्डं भवति। अस्तु, तेषां दण्डं भवति, परमात्मा सर्वं व्यवस्थां करोति, अहं तादृशम् अभिमानं न स्थापयामि इति अस्माकं सर्वेषां मनसि भवेत्। मह्यं तु बहु पूर्वं बहु एतादृशं भावः भवति स्म, किन्तु अनन्तरं ज्ञातम्, अहं किमपि न जानामि चेत् किम् अभिमानं करोमि इति। अस्तु, तस्यैव नाशः करोति दण्डनम् इति। प्रतर्दनम अभिमान से नाशः, मन की मजबूती दो देता है, इसीलिए वो जरूरी है। वो देने वाले भी यही परमात्मा है, तस्य स्मरणं कर्तव्यम् इत्येवं सारांशः अद्यतन नाम्नः। समापयामः वा अद्य? शुड वी फिनिश नौ? अस्तु, प्रभूतः इति श्वः अस्ति। एकैकस्य नाम्नः उपरि कियत् चर्चा अस्ति, सहस्रनामानि सन्ति चेत् सहस्रदिनानि अपेक्षन्ते। भवन्तः दातुं शक्नुवन्ति चेत् ममापि आनन्दः, ममापि पठनं भवति। धन्यवादः। धन्यवादः। श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।